नमस्ते प्रिय प्रेक्षकः। अत्र श्री वेदव्यासेन विरचितायाः श्रीमद् भगवद्गीतायाः ज्ञानविज्ञानयोगमिति सप्तम अध्यायः समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। अथ श्लोकस्य पदच्छेदः। त्रिभिः गुणमयैः भावैः येभिः सर्वम् इदं जगत् मोहितं न अभिजानाति माम् येभ्यः परमव्ययम्। अथ अन्वयः। त्रिभिः येभिः गुणमयैः भावैः इदं सर्वं जगत् मोहितम् अस्ति येभ्यः परम् अव्ययं मां न अभिजानाति। अन्ते सारांशश्च। सत्त्वरजस्तमो भूतानां भावानां रागद्वेषमोहादिविकारैः विश्वस्य समस्तजन्तवः मोहं प्राप्ताः भवन्ति। अथ तेषु विकारेषु अतीतं विषयविकाररहितं च मां कोऽपि न जानाति इति श्लोकस्य सारांशः। धन्यवादः।